श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं षष्ठः सर्गः हनुमतो ज्ञातत्व दुःखोस् अस्म्यतो यत्र कुत्रापि वर्तमानां सीताम् अन्विष्य त्वत्सकाशं प्रापयिष्यामि इत्याश्वास्य सुग्रीवो ह्रियमाण सीतयोत्सृष्टत्वा लब्धं कोशेयबद्धमाभरणं गुहात आनीय प्रार्पयत् दृष्टाभरणो रामस्तज्जानक्या एवेति परिज्ञाय प्रोद्बुद्धवियोगदुःखो बिलस्तः पन्नग इव भृशं निःश्वस्य कोऽसौ कुत्र्यो रावण इति पप्रच्छ पुनरेवाब्रवीत् प्रीतो राघवं रघुनन्दनम् अयमाख्याति ते राम सेवको मन्त्रिसत्तमः हनुमान्यन्निमित्तं त्वं निर्धनं वनमागतः लक्ष्मणेन सह भ्रात्रा वसतश्च वने तव रक्षसापहृता भार्या मैथिली जनकात्मजा त्वया वियुक्ता रुदती लक्ष्मणेन च धीमता अन्तरं प्रेप्सुना तेन हत्वा गृध्रं जटायुषं भार्या वियोगजं दुःखं प्रापितस्तेन रक्षसा भार्या वियोगजं दुःखं न चिरात्वं विमोक्ष्यसे अहं तामानयिष्यामि नष्टां देवश्रुतामिव रसातले वा वर्तन्तीं वा नभस्थले अहमानीय दास्यामि तव भार्यामरिन्दम इदं तथ्यं मम वचस्तवमवो हि मवेहित वचस्त्वम् अवेहि च राघव न शक्या सा जरायितुमपि सिद्धैसु सुरासुरैः तव भार्या महाबाहो भक्ष्यं विषकृतं यथा त्यज शोकं महाबाहो तां कान्ताम् आनयामि ते अनुमानात्तु जानामि मैथिली सा न संशयः ह्रियमाना मया दृष्टा रक्षसा रौद्रकर्मणा क्रोशन्ती राम रामेति लक्ष्मणेति च विस्वरं स्फुरन्ती रावणस्याङ्गे आङ्के पन्नगेन्द्रवधूर्यता आत्मना पञ्चमं मां हि दृष्ट्वा शैलतले स्थितम् उत्तरीयं तया त्यक्तं शुभान्याभरणानि च तान् यस्माभिगृहीतानि निहितानि च राघव आनयिष्याम्यहं तानि प्रत्यभिज्ञातुमर्हसि तमब्रवीत्ततो रामः सुग्रीवं प्रियवादिनम् आनयस्व सखे शीघ्रं किमर्थं प्रविलम्बसे एवमुक्तस्तु सुग्रीवः शैलस्य गहनां गुहां प्रविवेश तत शीघ्रं राघवप्रियकाम्यया उत्तरीयं गृहीत्वा तु स तान्याभरणानि च इदं पश्येति रामाय दर्शया मास वानरः ततो गृहीत्वो वासस्तु शुभान्याभरणानि च अभबद्धपसंरुद्धो निहारेणेव चन्द्रमाः सीतास्नेहप्रवृत्तेन स तु बाष्पेन दूषितः हा प्रियेति रुदन्तैर्यं मृत्सृज्य न्यपतश्चितौ हृदि कृत्वा स बहुशस्ततमलङ्कारमुत्तमं निशश्वासभृशं सर्पो बिलस्त इव रोषितः अविच्छिन्नाश्रुवो श्रुवेगस्तु सौमित्रीं प्रेक्ष्य पार्श्वतः परिदेवयितुं दीनं रामः समुपचक्रमे पश्य लक्ष्मण वैदेह्य सन्त्यक्तं ह्रियमाणया उत्तरीयमिदं भूमौ शरीराद्भूषणानि च शाद्वलिन्यां
ध्रुवं भूम्यां सीतया ह्रियमानया उत्सृष्टं भूषणमिदं तथा रूपं हि दृश्यते एवमुक्तस्तु रामेण लक्ष्मणो वाक्यमब्रवीत् नाहं जानापि केयूरे नाहं जानामि कुण्डले नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात् ततस्तु राघवो वाक्यं सुग्रीवमिदमब्रवीत् ब्रूहि सुग्रीवकं देशं ह्रियन्ती लक्षिता त्वया रक्षसा रौद्ररूपेण मम प्राणप्रिया हृता क्व वा वसति तद्रक्षो महद्व्यसनदं मम यन्निमित्तमहं सर्वान् नाशयिष्यामि राक्षसान् हरता मैथिलीं येन मां च रोषयता ध्रुवम् आत्मनो जीवितान्यताय मृत्युद्वारमपावृतं मम दयितमतमाहृतावनात् रजनी चरणो चरेण विमत्य येन सा कथयं मम रिपुं तमद्य वै प्लवगपते यमसन्निधिं नयामि इत्याश्रे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे षष्ठः सर्गः।